अभिवादे अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। केन्द्रीय गृह सहकारिता मन्त्री अमित शाहः अद्य भोपालनगरे राज्यस्तरीय सहकारिता सम्मेलने कुर्यात् सहभागम्। सम्मेलने एतस्मिन् सहकारिता क्षेत्रे मध्यप्रदेश सम्बद्धानाम् उपलब्धीनाम् अथ नवाचाराणां च जायेत प्रदर्शनम्। मुर्शिदाबाद जनपदे सांप्रदायिक हिंसा विषये केन्द्रीय गृह सचिवस्य संज्ञानं पश्चिम बंगाल राज्यस्य मुख्य सचिवेन तत्रत्येन आरक्षि महानिदेशकेन च सह असौ चर्चितवान्। तत्र सामान्य स्थितिं सुनिश्चेतुं पर्याप्त पदक्षेपार्थं तत्पक्षतः विनिर्देशः। भारतस्य अफ्रीका महाद्वीपीय देशानां च मध्ये समुद्रक्षेत्रे सहयोगं संवर्धयितुं प्रथमः बहुपक्षस्तरीयः अभ्यासः अद्य प्रभृति तंजानिया देशे आरभेत। जलियांवालाबाग इत्येतेन सम्बद्धस्य कुत्सित नरसंहार प्रकरणस्य अद्य षडधिकशततमवर्षपूर्तिः। गतशताब्द्याः 19 वर्षे अद्य एव शस्त्रविरहितान् जनान् आलक्ष्य आङ्ग्लप्रशासनेन क्रूरतया प्रहृताः आसन् गोलिकाः। अथ संयुक्तराज्य अमेरिकीयस्य राष्ट्रपतेः डोनाल्ड ट्रम्प इत्येतस्य पुनरपि वाणिज्यिककरविषये कथञ्चित् विचारपरिवर्तनं। सौविध्यसम्पन्नदूरभाषयन्त्राणि सङ्गणकादीनि अन्यानि उपकरणानि च साम्प्रतिकवाणिज्यिककरदृष्ट्या असम्पृक्तानि इति तत्पक्षतः उद्घोषः। साम्प्रतं वार्ताः विस्तृतीकृताः। केन्द्रीय गृह सहकारिता मन्त्री अमित शाहः अद्य भोपालनगरे राज्यस्तरीय सहकारिता सम्मेलने सहभागं कुर्यात्। एतस्मिन् सम्मेलने सहकारिता क्षेत्रे मध्यप्रदेश सम्बद्धानाम् उपलब्धीनाम् अथ नवाचाराणाम् अपि प्रदर्शनं जायेत इति अवधातव्यम्। केन्द्रीय गृह सहकारिता मन्त्री अमित शाहः तावत् राज्यस्तरीय सहकारिता विभागस्य कार्याणां विशेषतः समीक्षणं कुर्यात्। केन्द्रीय गृहमंत्री अमित शाहः ह्यः प्रभृति महाराष्ट्र राज्यस्य द्विदिवसीय प्रवासे आसीत्। तेन तावत् ह्यः रायगढ़ दुर्गे छत्रपति शिवाजी महाराजस्य पुण्यतिथ्यवसरे श्रद्धाञ्जलिः समर्पितः। एतस्मिन् हि श्रद्धाञ्जलि समर्पण कार्यक्रमे मुख्यमंत्री देवेन्द्र फडणवीस इत्यसौ उपमुख्यमंत्री अजित पवार इत्यसौ च उपस्थितौ आस्ताम्। एतस्मिन् च कार्यक्रमे अमित शाहः प्रोक्तवान् यत् शिवाजी महाराजेन हिन्दवी स्वराजाख्यस्य सुशासनस्य उत्तमम् उदाहरणं प्रस्तुतमासीत् इति। मैं राजमाता जिजाऊ को मनपूर्वक प्रणाम करना चाहता हूं, क्योंकि मैंने शिव चरित्र को पढ़ा है। जिजाऊ ने छत्रपति को न केवल जन्म दिया, उनको स्वराज, स्वधर्म और स्वभाषा का पुनरुद्धार करने की प्रेरणा भी जिजाऊ ने दी। एक बाल शिवा को, समग्र देश को स्वतंत्र कराने का विचार भी जिजाऊ ने दिया और एक बाल शिवा को हिंदवी स्वराज के संस्थापक बनाने का विचार भी जिजाऊ ने दिया। अमित शाहेन सहैव उक्तं यत् शिवाजी महाराजः अर्थात् संकल्पविशेषः, समर्पणशेषः, स्वराजोच्छ्वासः च इति। मैं उस व्यक्ति के ऐतिहासिक राज्यसभा में खड़ा हुआ था जिसने हिंदुस्तान के कण कण में स्वधर्म के लिए, स्वभाषा के लिए, स्वराज के लिए मरने की एक अमर जिजीविषा पैदा करने का काम किया। चारों ओर आदिलशाही, मुगलशाही, निजामशाही से घिरा हुआ ये महाराष्ट्र हिंदवी स्वराज में बदल गया और कुछ ही सालों में यहां से अटक से कटक तक, बंगाल तक, दक्षिण में तमिलनाडु तक, गुजरात समेत समग्र देश को स्वराज का स्वप्न सफल होता हुआ दिखाई पड़ा। पश्चिम बंगाल राज्यस्य मुर्शिदाबाद जनपदे सांप्रदायिक हिंसां समीक्ष्य ह्यः केन्द्रीय गृह सचिवः
गोविन्दमोहनः पश्चिमबङ्गालराज्यस्य मुख्यसचिवेन अथ तत्रत्येन आरक्षिमहानिदेशकेन दृश्यश्रव्यतन्त्रीयसमुपवेशनमाध्यमेन चर्चितवान्। केन्द्रीयगृहसचिवः राज्यप्रशासनं परामृष्टवान् यत् शीघ्रमेव सामान्यस्थितिः तत्र जायेत, तदर्थं पर्याप्तपदक्षेपाः विधेयाः। केन्द्रीय गृहसचिवेन गोविन्दमोहनेन तावत् केन्द्रीयसीमासुरक्षाबलीयान् भटान् समेत्य राज्याय सर्वसम्भवसहायतायाः आश्वासनमपि प्रदत्तम्। केन्द्रीय गृहसचिवः अवदत् यत् मुर्शिदाबाद जनपदे स्थानीयस्तरे केन्द्रीयसीमासुरक्षाबलीयान् 300 संख्याकान् भटान् समेत्य राज्यप्रशासनस्य अनुरोधं निध्याय इतोपि भटानां 5 दलानि नियोजितानि सन्ति। एतन्मध्ये पश्चिमबङ्गालराज्यस्य आरक्षिमहानिदेशकेन उक्तं यत् मुर्शिदाबादनगरे स्थितिः संघर्षपूर्णा सती अपि नियन्त्रणे अस्ति। एतावता सार्धैक-50 संख्याकाः उपद्रविणः तत्र निगृहीताः अपि। पश्चिमबङ्गालराज्यपालः CV आनन्द बोस् इत्यसौ उक्तवान् यत् तेन मुर्शिदाबादस्थितिविषये विभिन्नराजनीतिकदलानां सदस्यैः सह चर्चा विहिता। तेन उक्तं यत् न्यायालयेन स्थितेः गाम्भीर्यानुगुणं समुचितः निर्णयः विहितः इति। Calcutta High Court has ordered the deployment of central forces in the riot affected areas of West Bengal, including Murshidabad. Immediately on receipt of information about the riot, as Governor, I have taken it up with the competent authorities of the Government of India and the state government the need to deploy central forces to maintain peace and bring normalcy in those riot-affected areas. इतः पूर्वं मुर्शिदाबाद हिंसा प्रकरणम् आलक्ष्य केन्द्रीय मन्त्री गिरिराज सिंहः पश्चिमबङ्गालस्य ममता प्रशासनम् अधिक्षिप्तवान्। तेन सबलमुक्तं सनातनधर्मावलम्बिनां समेषां हि जनानां सुरक्षा मुख्यमन्त्रिपदासीनायाः ममता बनर्जी इत्येतस्याः नैतिकम् उत्तरदायित्वमस्ति इति। ममता बनर्जी बंगाल की सरकार की मुखिया हैं। उनके लिए केवल मुसलमान ही नहीं है वोट बैंक, उनकी जिम्मेदारी है हिंदुओं की भी रक्षा करें। मुर्शिदाबाद की घटना दिखा रहा है कि बंगाल से अब हिंदू पलायन करने को मजबूर हो रहे हैं। ये कह दें ममता बनर्जी, क्या बंगाल का हिंदू बंगाल छोड़ दे उनके रहते? ये दुर्भाग्यपूर्ण है। पूरे देश में ये घटना लोगों को दिल दहलाने वाली घटना है कि सरकार के समक्ष ये घटना हो रही है। एक दिन 2 बार 3 बार 4 बार, ये हद की सीमा पार। भारतस्य अफ्रीका महाद्वीपीय देशानां च मध्ये समुद्रक्षेत्रे सहयोगं संवर्धयितुं प्रथमः बहुपक्षस्तरीयः अभ्यासः अद्य प्रभृति तंजानिया देशे आरभेत। राजधान्यां दार एस सलाम इत्यत्र एप्रिल मासस्य 18 दिनाङ्कं यावत् बहुपक्षीयः एषः अभ्यासः भवेत्। राष्ट्रियान्वीक्षणाभिकरणस्य दलम् 2008 मुम्बय्याक्रमणस्य आरोपिणं तहवुर राणा इत्येतमालक्ष्य निरन्तरं परिपृच्छाक्रमं सम्पादयदस्ति। NIA इत्येतेन राष्ट्रियान्वीक्षणाभिकरणेन तहवुर राणा इत्येतस्य लश्कर ए तैयबा इत्याख्येन आतङ्किसङ्घटनेन सह सम्बन्धविषये प्रश्नाः विहिताः। तावत् तहवुर राणा इत्यसौ परिपृच्छाकर्मणि एतस्मिन् न कथमपि सहकरोति, यतः अधिकाधिकप्रश्नानाम् उत्तरणे असौ नाहं जाने न स्मरणे मे अनेकवर्षावधिके अतीते न किमपि स्मृतिपथे मे इत्येव प्रायः वदति इत्येवं सूच्यमानमस्ति। दिवसद्वयीय भारतयात्रायाम् आगतः इटली देशस्य उपप्रधानमन्त्री विदेशप्रकरणानां राष्ट्रान्तरीयसहयोगस्य च मन्त्री एंटोनियो ताजानी इत्यसौ राष्ट्रपतिपदासीनां द्रौपदी मुर्मुवर्याम् अमिलत्। एतस्मिन्नेव क्रमे नेतृभ्याम् उभाभ्यां द्विपक्षस्तरीयादीनि अनेक वैश्विकप्रकरणानि अपि विशेषतः चर्चितानि।
षड्वर्षपूर्वं केन्द्रीयारक्षितारक्षिदलस्य हौतात्म्यं गतस्य वीरसैनिकस्य हेमराजस्य वीरपत्नीं प्रति भ्रातुः कर्तव्यनिर्वहणपरां स्वप्रतिज्ञां पूरयितुं लोकसभाध्यक्षः ओम बिरला इत्यसौ पुनरपि सम्पूर्णतः सन्नद्धः दृष्टः। वस्तुतः पुलवामा प्रकरणे वीरसैनिकस्य हेमराजस्य हौतात्म्यात् षड्वर्षावधेः पश्चात् तस्य पुत्र्याः विवाहस्य पूर्वावसरे लोकसभाध्यक्षः ओम बिरला इत्यसौ वीरपत्न्याः मधुबालायाः भ्राता भूत्वा नववध्वर्थं वस्त्रादीनि उपायनानि प्रदत्तवान्। एतत् भावपूर्णं दृश्यं तत्र उपस्थितान् सर्वान् भावुकान् विहितवत्। वस्तुतः हौतात्म्यं गतस्य हेमराजस्य अभावे अपि लोकसभाध्यक्षस्य ओम बिरला इत्येतस्य सततं विशिष्टव्यवहारप्रदर्शनं तु सर्वान् प्रेरितवत्। जलियांवालाबाग इत्येतेन सम्बद्धस्य कुत्सितनरसंहारप्रकरणस्य अद्य षडधिकशततमवर्षपूर्तिः अस्ति। गतशताब्द्याः 19 वर्षे अद्य एव शस्त्रविरहितान् अनेकजनान् आलक्ष्य आङ्ग्लप्रशासनेन क्रूरतया तत्र गोलिकाः प्रहृताः आसन् इति इतिहासे अपि सर्वम् अंकितमस्ति। संयुक्तराज्य अमेरिकीयस्य राष्ट्रपतेः डोनाल्ड ट्रम्प इत्येतस्य पुनरपि वाणिज्यिककरविषये कथञ्चित् विचारपरिवर्तनं जातमस्ति। सौविध्यसम्पन्नदूरभाषयन्त्राणि, सङ्गणकादीनि अन्यानि उपकरणानि च साम्प्रतिकवाणिज्यिककरदृष्ट्या असम्पृक्तानि इति तावत् राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ तावत् उद्घोषितवान्। इंडियन प्रीमियर लीग इत्याख्यायां प्रथितायां क्रिकेट प्रतियोगितायां ह्यः स्पर्धाद्वयं जातम्। प्रथमस्पर्धायां लखनऊ सुपर जायंट्स इत्येतद्दलं गुजरात टाइटन्स इत्येतद्दलं षट् स्तोभरक्षापुरस्सरं पराजितवत्। तत्र स्पर्धाक्रीडकरूपं सम्मानम् एडन मार्करम् इत्यसौ समर्जितवत्। अथ द्वितीयायां धावनाङ्कप्रपूरितायां रोमाञ्चपूर्णायां स्पर्धायां सनराइजर्स हैदराबाद इत्येतद्दलं पंजाब किंग्स इत्येतद्दलम् 8 स्तोभरक्षापुरस्सरं पराजितवत्। एतस्यां हि स्पर्धायां स्पर्धाक्रीडकरूपेण सम्मानेन तीव्रतरशताधिकधावनाङ्कार्जकः अभिषेक शर्मा इत्यसौ सभाजितः जातः। संस्कृतप्रियाः वार्तावलीवीक्षकाः यथा पूर्वं भवन्तः जानन्ति एव यत् अद्य रविवासरः, अतः वार्तावल्याः अभिनवाङ्कस्य पुनः प्रसारणं प्रातः 7:30 जायेत इति। तावत् पश्यन्तु एतदङ्कसम्बद्धमेव लघुप्रचारचलच्चित्रम् एतत्। काले च यो विक्रमते सुधीरः प्राचीनैः अस्मिन् अंशे विवादः न कृतः। तत्र किं सौन्दर्यमस्ति इत्येव दृष्टवन्तः। तमिळ् भाषा वा भवतु, आन्ध्रभाषा वा भवतु, संस्कृतभाषा वा भवतु। शिव शिव शक्तिनाथं संहारं शं स्वरूपम्। एतत् वार्ता संस्करणं तावत् एतेन सहैव सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।